श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। एकं वेगवती मध्ये हस्तिशैले च दृश्यते उपमाया फलभावेन स्वयं व्यक्तं परं महः। ईष्टे गमयितुं पारम् एष सेतुरभङ्गुरः। यत्र सारस्वतं स्रोतो विश्राम्यति विशृङ्खलं जयति जगदेकसेतुः। वेगवती मध्यलक्षितो देवः प्रशमयति यः प्रजानां प्रथितां संसारजलधिकल्लोलान्। विभातु मे चेतसि विष्णुसेतुः वेगापगावेगविघातहेतुः। अम्भोजयोनेर्यदुपज्ञमासीत् अभङ्गरक्षाहयमेधदीक्षा। चतुरानन सप्ततन्तु गोप्ता सरितं वेगवतीमसौ निरुन्धन्। परिपुष्यति मङ्गलानि पुंसां भगवान् भक्तिमतां यथोक्तकारी। श्रीमान् पितामहवधू परिचर्यमाणः शेते भुजङ्गशयने स महाभुजङ्गः। प्रत्यादिशन्ति भवसञ्चरणं प्रजानां भक्तानुगन्तुरिह यस्य गतागतानि। प्रशमितहयमेधव्यापदं पद्मयोनेः श्रितजनपरतन्त्रं शेषभोगे शयानं। शरणम् उपगताः स्मः शान्तनिःशेषदोषं शतमखमणिसेतुं शाश्वतं वेगवत्याः। शरणमुपगतानां सोऽयमादेशकारी शमयति परितापं सम्मुखः सर्वजन्तोः। शतगुणपरिणामः सन्निधौ यस्य नित्यं वरवितरणभूमा वारणाद्रीश्वरस्य। काञ्चीभाग्यं कमलनिलया चेतसोऽभीष्टसिद्धिः कल्याणानां निधिरविकलः कोऽपि कारुण्यराशिः। पुण्यानां नः परिणतिरसौ भूषयन् भोगिशय्यां वेगासेतुर्जयति विपुलो विश्वरक्षैकहेतुः। वेगासेतोरिदं स्तोत्रं वेङ्कटेशेन निर्मितं ये पठन्ति जनास्तेषां यथोक्तं कुरुते हरिः। कार्तिकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीमते निगमान्तमहादेशिकाय नमः।